अथ 56 सर्गः। ततस्तु शिंशपामूले जानकीम् पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तम् प्रस्थितम् सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्विता वाक्यम् हनूमन्तमभाषत। यदि त्वम् मन्यसे तात वसैकाहमिहानघा क्वचित्सु संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चैवाल्पभाग्याय सान्निध्यात्तव वानर शोकस्यास्याप्रमेयस्य मुहूर्तम् स्यादपि क्षयः। गते हि हरिशार्दूल पुनः सम्प्राप्तये त्वयि प्राणेष्वपि न विश्वासो मम वानरपुङ्गव। अदर्शनम् च ते वीर भूयो माम् दारयिष्यति दुःखाद्दुःखतरम् प्राप्ताम् दुर्मनः शोककर्षिताम्। अयम् च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहत्सु सहायेषु हर्यृक्षेषु महाबलः। कथम् नु खलु दुष्पारम् सन्तरिष्यति सागरम् तानि हर्यर्क्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानाम् सागरस्यापि लङ्घने शक्तिः स्याद्वै न ते यस्य तव वा मारुतस्य वा। तदत्र कार्यनिर्बन्धे समुत्पन्ने दुरासदे किम् पश्यसि समाधानम् त्वम् हि कार्यविशारदः। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्नयशस्यस्ते फलोदयः। बलैस्तु सङ्कुलाम् कृत्वा लङ्काम् परबलार्दनः मान्नयेद्यदि काकुत्स्थस्तत्तस्य सदृशम् भवेत् तद्यथा तस्य विक्रान्तमनुरूपम् महात्मनः। भवत्याह वशूरस्य तथा त्वमुपपादय तदर्थोपहितम् वाक्यम् प्रश्रितम् हेतुसंहितम्। निशम्य हनुमान् वीरो वाक्यमुत्तरमब्रवीत् देवि हर्यर्क्षसैन्यानामीश्वरः प्लवताम्बरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणाम् कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेहि सुग्रीवः प्लवगाधिपः। तौ च वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीम् लङ्काम् सायकैर्विधमिष्यतः सगणम् राक्षसम् हत्वा न चिराद्रघुनन्दनः त्वामादाय वरारोहे स्वाम् पुरीम् प्रति यास्यति। समाश्वसि हि भद्रम् ते भवत्वम् कालकाङ्क्षिणी क्षिप्रम् द्रक्ष्यसि रामेण निहतम् रावणम् रणे निहते राक्षसेन्द्रे च सपुत्रामात्यबान्धवे त्वम् समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रमेष्यति काकुत्स्थो हर्यृक्षप्रवरैर्युतः यस्ते युधि विजित्यारीम् छोकम् व्यपनयिष्यति। एवमाश्वास्य वैदेहीम् हनूमान् मारुतात्मजः गमनाय मतिम् कृत्वा वैदेहीमभ्यवादयत् राक्षसान् प्रवरान् हत्वा नाम विश्राव्य चात्मनः समाश्वास्य च वैदेहीम् दर्शयित्वा परम् बलम् नगरीमाकुलाम् कृत्वा वञ्चयित्वा च रावणम् दर्शयित्वा बलम् घोरम् वैदेहीमभिवाद्य च प्रतिगन्तुम् मनश्चक्रे पुनर्मध्येन सागरम्। ततः स कपिशार्दूलः स्वामि सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठमरिष्टमरिमर्दनः तुङ्गपद्मकजुष्टाभिर्नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैर्लोचनैरिव धातुभिः तोयौघनिस्वनैर्मन्द्रैः प्राधीतमिव पर्वतम् प्रगीतमिव विस्पष्टम् नानाप्रस्रवणस्वनैः देवदारुभिरुद्धूतैरूर्ध्वबाहुमिव स्थितम् प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्वनैः
वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैराशीविषोत्तमैः नीहारकृतगम्भीरैर्ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रमालिभिः कूटैश्च बहुधा कीर्णम् शोभितम् बहुकन्दरैः सालतालैश्च कर्णैश्च वंशैश्च बहुभिर्वृतम् लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतम् नानामृगगणैः कीर्णम् धातुनिष्यन्तभूषितम् बहुप्रस्रवणोपेतम् शिलासञ्चयसङ्कटम् महर्षियक्षगन्धर्वकिन्नरोरगसेवितम् लतापादपसम्बाधम् सिंहाधिष्ठितकन्दरम् व्याघ्रादिभिः समाकीर्णम् स्वादुमूलफलद्रुमम् आरुरोहानिलसुतः पर्वतम् प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलक्रान्ता रम्येषु गिरिसानुषु सघोषाः समशीर्यन्तशिलाश्चूर्णीकृतास्ततः सतमारुह्य शैलेन्द्रम् व्यवर्धत महाकपिः दक्षिणादुत्तरम् पारम् प्रार्थयन् लवनाम्भसः अधिरुह्य ततो वीरः पर्वतम् पवनात्मजः ददर्श सागरम् भीमम् भीमोरगनिषेवितम् समारुत इवाकाशम् मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तराम् दिशम् स तदा पीडितस्तेन कपिना पर्वतोत्तमः ररासविविधैर्भूतैः प्राविशद्वसुधातलम् कम्पमानैश्च शिखरैः पतद्भिरपि च द्रुमैः तस्योरुवेगोन्मथिताः पादपाः पुष्पशालिनः निपेतुर्भूतले भग्नाः शक्रायुधहता इव कन्दरोदरसंस्थानाम् पीडितानाम् महौजसा सिंहानाम् निनदो भीमो नभो भिन्दन् हि शुश्रुवे त्रस्तव्या विद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरोरगगन्धर्वयक्षविद्याधरास्तथा पीडितम् तम् नगवरम् त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलम् 10 योजनविस्तारस्त्रिंशद्योजनमुच्छ्रितः धरण्याम् समताम् यातः समभूव धराधरः सलिलङ्घयिषुर्भीमम् सलीलम् लवनार्णवम् कल्लोलास्फालवेलान्तमुत्पपातनभो हरिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 56 सर्गः।